भगवान विष्णु षोडशनाम स्तोत्र। औषधे चिन्तयते विष्णुं भोजनं च जनार्दनं शयने पद्मनाभं च विवाहे च प्रजापतिं युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमं नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दं सङ्कटे मधुसूदनं कानने नारसिंहं च पावके जलशायिनं जलमध्ये वराहं च पर्वते रघुनन्दनं गमने वामनं चैव सर्वकार्येषु माधवं। षोडशेतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्ते विष्णुलोके महीयते। इति विष्णु षोडशनामस्तोत्रं संपूर्णम्।